সরো নাও। ଏଇ ଅନିଲ ଅନିଲ ଏବେ ଏବେ नवघनरुचिरं संयुक्तं त्याग्रजेनं भद्रायां मम भागे रथतृणयुतं ब्रह्मरुद्रेन्द्रवन्द्यं देवानामसारमेकं स्वजनपरिवृतं सामगां ध्यानावस्थित तद्गतेन मनसा पश्यन्ति जङ्गयोगिनो यस्यान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय सपरिवाराय। भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं पुण्डरीकाख्यो मङ्गलं गरुडध्वज। ॐ माधवो माधवो वाक्यं माधवो माधवो हरि स्मरन्ति साधवा नित्यं सर्वकार्येषु माधव। একটু ସମସ୍ତଙ୍କୁ ଟିକେ ଦିଅ। କର ବଳ ଧର। ওম জাতো সূর্যাগ্রে ক্ষিতিসা ভবনে দেবী কৌশল্যাদরে ত্রেতায়াং যজ্ঞ রক্ষণে সদা দক্ষ শ্রীরাম সুয়ং সুশান্তম স্পবক্তমিলঘনবপুষম সূর্যবংশে সুজাতম বন্দে বৃহজাতম দশমদন পুরম কুর্বন্তু তে মঙ্গলম। ସମସ୍ତେ କହିଦେବି। ওম নমো ব্রহ্মণদেবায় ব্রহ্মণহিতায় শ্রীমদ্গীতায় কৃষ্ণায় গোবিন্দায় নমঃ। ଦେଇକି ତ ସମସ୍ତେ ଟିକେ ଖୋଇଦିଅ। ଟିକେ ଚଖିବ। ଦେଇକି। ଖାଲି କାଢି ଦେଇକି ଚାମଚ। ହଁ। ହଁ। ବାସ୍ ତାପରେ ହଁ। ଏଇ ଭାଇ ଦେଇଦେଲା, ଭାଇ ଦେଇଦେଲା। ଏଇ ଅଙ୍କଲ ଦେବେ। ଧର କ୍ୟାମେରା ଧର ପୁଅ, ଧର କ୍ୟାମେରା। দেখা ବାବା। ଏଇ ଏଇଠି ଏଇଠି ଅଙ୍କଲ ଦେଲେ। ଏପଟେ ଏପଟେ ଚିନ୍ତା ଭାଇ ଦେଲେ। ହଁ। ହଁ, ସୁନା ତାକୁ ଟିକେ କଢ଼େଇ ଦିଅ, ଏଠି କଢ଼େଇ ଦିଅ, କଢ଼େଇ ଦିଅ, କଢ଼େଇ ଦିଅ। ଶୋଇଦିଅ। ଚିନୁ ଆଣ୍ଟିକୁ ଦେଇ, ଚିନୁ ଆଣ୍ଟିକୁ ଦେଇ। ओम कश्यपस्य त्रियायुषं जमदग्ने त्रियायुषं देवाना त्रियायुषं कर्मासु त्रियायुषं। उठे बघा। ହଁ, ଉଠେ ବସ। ହାତରୁ ଭିତରେ ନମସ୍କାର କରିଦିଅ। ଦେଖି ନମସ୍କାର ନମସ୍କାର। ଓମ୍ ତୁମେବ ମାତାଶ୍ଚ ପିତା ତୁମେବ ତୁମେବ ବନ୍ଧୁଶ୍ଚ ସଖା ତୁମେବ ତୁମେ ବିଦ୍ୟାଦ୍ରବିଣಂ ତୁମେବ ତୁମେବ ସର୍ବଂ ମମ ଦେବ ଦେବ। ଓମ୍ ଗଭୀଷ ପତ୍ରୋ ନବଜାତ ହରି କାନି ଦେଖା କୁମାର। ନମ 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 ନମ। ଜାଣି ତୁ ମାମା ପାଖକୁ ଯା ଯା। वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं। ॐ तद्विष्णु परमं पदं सदा पश्यन्ति सूरय दिवीव चक्षु राततं। ॐ विष्णवे नमो नारायणाय सपरिवाराय स्वपरिवाराय नमस्ते। पुष्पमालां समर्पयामि। ताय च हिताय कृष्णाय गोविन्दाय नमो नमः। हृदय साङ्गपरत्र उपनिषदै गायन्ति जगतामगां ध्यानावस्थित तद्गतेन मनसां पश्यन्ति जगज्योतिरो यस्यान्तं विदुषुरासुरगणा विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं। ॐ नमो भगवते वासुदेवाय जगन्नाथाय बलभद्राय उमासुभद्रादेवी सुदर्शनाय तव चरणारविन्दयुगले पुष्पाञ्जलि समर्पयामि। मन्त्रपुष्पं समर्पयामि, पूजापुष्पं समर्पयामि। नागस्य पुत्र श्रीमद श्रीमान् जयदेवव्यवर्ण अस्मिन् भाजयामि पुण्यतया नामधस्य मम ଦେବାଂଶ। देवांश नामधस्य कायिक वाचिक मानसिक धर्म अर्थ काम मोक्ष चतुर्थ फलत्यार्थं वासुदेवाय सपरिवाराय तव चरणारविन्दयुगले।